सुमध्याह्नम् उपविशतु। भोजनं सम्यक् खादितवन्तः वा? समीचीनम् आसीत् वा? सर्वे भोजनम् आनीतवन्तः वा? अनन्तु किं भोजनम् आनीतवान् अद्य? अन्नं कारवेल फर्ज तक्रं च। अद्य किं भोजनम् आनीतवती? अहं रोट्टिका चणकभर्ज च खादितवती। सर्वे आगतवन्तः? भोजनानन्तरं नाशी कैलास अतुल्य अनघाचार्या आगतवन्तः। किम् अभवत्? समीपगृहे श्वानगृह समीपे आरक्षकचोर क्रीडा कुर्वन्ति। तादृशक्रीडा श्वानगृहं गत्वा कुर्वन्ति? तत्र श्वान अस्ति किल? नास्ति आचार्य। काशी एव शुनकरूपेण अभिनयित्वा श्वानगृहे प्रवेशितवान्। एवं वा? बहु कष्टमेव भवति। किमपि भविष्यति चेत् किं कुर्मः? कदाचित् कापि अवाखादा भवति चेत् किं कुर्मः? किमपि न जाने। अहं गत्वा तान् आनयामि। अहं किञ्चित् समयं श्वानगृहे उपविशामि। मास्तु मास्तु, अहं शुनकरूपेण अभिनयामि। तेन कारणेन अहम् उपविशामि। भवान् एतावत् पर्यन्तं श्वानगृहे उपविष्टवान् किल? मास्तु मास्तु, अहमेव शुनकः। अस्माभिः अपि उपवेष्टितव्या। अहमेव अन्तर्भागे उपवेश्यामि। भवन्तः तु आरक्षकचोररूपेण अभिनयित्वा क्रीडन्तु। आदित्ये, त्वम् आगच्छ। आवयो काशीं श्वानगृहात् बहिः नयामः। हे छात्रा, किं कुर्वन्ति? श्वानगृहस्य समीपे सर्वे कक्ष्यां प्रविशन्तु। काशी शुनकरूपेण अभिनयित्वा श्वानगृहे उपविशति। एवं चेत् तस्य इच्छा समाप्तिपर्यन्तं तत्रैव उपविशतु। भवन्तः सर्वे कक्ष्यां प्रविशन्तु। अहं भवजेताभवम्। का त्वं श्वानगृहं संप्रवेश्य कीलितवान्? मेरिकुट्टी अध्यापिका भवान्। मेरी अध्यापिका वा? सा अस्माकं कुटुम्बशत्रु भवति। एकं कार्यम् अस्ति। एषः एव उचितः अवसरः। तस्य एकं दुष्कर्मं करोमि अहम्। ओ छात्र, अहं त्वां मोचयामि। तस्मात् पूर्वं मया तु भवता एकं छायाचित्रं जङ्गमदूरवाण्यां स्वीकरणीयम्। हे बाला, एतत् किञ्चित् समयम् एवं गृह्णातु। एवं गृह्णातु। छायाचित्रं सम्यक् स्वीकृतमस्ति। शक्यते चेत् वार्ता प्रथमपुटे एव दातव्या। तद् वर्णचित्रम् एव। तद् चिन्ता नास्ति, सायङ्काले पश्यामः भवान्।
विद्यालये छात्रां श्वानगृहे सम्प्रवेशकीलितां मूवाറ്റുപുഴ कक्ष्यां प्रश्नोत्तरवेळयां प्रत्युत्तरं न दत्तवन्तं छात्रम् अध्यापिका श्वानगृहे सम्प्रवेशकीलयित्वा शिक्षितवती इळङ्गवं सर्वकार LP विद्यालये पाठयन्ती मेरिकुट्टी अध्यापिका चतुर्थकक्ष्यायां പഠിതവസന്തം കാശി നാമ വിദ്യാർത്ഥിയും സമീപഗൃഹസ്യ ശ്വാനഗൃഹേ സംപ്രവേശ്യ ദോഷാരോപിതാം അധ്യാപികാം നിഷ്കാസയിതും ഭിന്ന ഭിന്ന രാഷ്ട്രീയ സംഘടന വിദ്യാലയം പ്രതി പ്രതിഷേധധർണാം ചാലയന്തി. പ്രതിഷേധധർണവാ ഏതത്തു സ രാഷ്ട്രീയ നേതുഃ ആസൂത്രിതം കുബുദ്ധി ഭവതി. मेरी अध्यापिका निष्कासयतु मेरी अध्यापिका निष्कासयतु हुक्कुगृहे संप्रवेश हुक्कुगृहे संप्रवेश तस्य भावी नाशयिता तस्य भावी नाशयिता अस्माकं छात्रं बन्धिता अस्माकं छात्रं बन्धिता कारागृहे स्थापयतु मेरी अध्यापिका स्थापयतु जनाः सत्यं ज्ञात्वा प्रतिषेधं कुर्वन्ति. पिचेदुषा भवतः अभिप्रायः कः? काशी श्वानगृहं सम्प्रवेशकीलितवती मेरिकुट्टी अध्यापिका नास्ति खलु. सत्यं किमपि भवति. दिनपत्रिकया चित्रसहितं वार्ता आगता. तत्र श्वानगृहे भवितबालं कीलितं श्वानगृहं च दृष्टं शक्यते. एवं चिन्तयति चेत् दोषं मेरिकुट्टी अध्यापिकायां भवति. तदतु विद्यादिशा तस्य नेतृत्वं स्वीकृत्य वदति किल. अहं पत्रवार्ता एवं विश्वसिमि. तेन कारणेन तैः सह प्रतिषेधार्थम् अहमपि गच्छामि. मेरी अध्यापिका स्थापयतु निष्कासयतु मेरी अध्यापिका निष्कासयतु निष्कासयतु शुनकगृहे संप्रवेश्य तस्य भावी नाशयिता अस्माकं छात्रां बन्धिता द्वादश संवत्सरं विदेशे कारागृहे निवृत्तः केरलीयुवकः निष्करणं प्राप्तः. मादकवस्तूनि सुखिये हस्ते निहितः कारणेन सौदिराष्ट्रस्य आरक्षकेन अपराधाभियोगः. मूवाറ്റുപുഴ स्वदेशी काशी नाम युवकः 12 संवत्सरं विदेशकारागृहवासानन्तरं निष्करणं प्राप्य अद्य सुगृहं प्राप्तति. उद्योगार्थं विदेशं प्रस्थिता तस्य हस्ते मित्रेण दत्तः सम्मानपीडिकायां मादकवस्तूनि आसीत्. तत् अनाज्ञातः सः सौदी व्योमयानस्थानके आरक्षकेन अपराधाभियोगः अभवत्. किन्तु वर्षानन्तरं तस्य निरपराधित्वं बोधितावसरे एव तत्तः अपराधीं केरळराज्यात् आरक्षकेन आगलितः स्म. एतत्तु तस्य मोचनस्य मार्गदर्शनम् अभवत्. गल्फ् राष्ट्रे प्रवर्तिता केरळ प्रवासी असोसिएशन् नाम सङ्घटना अस्य मोचनाय पुरस्तात् प्रवर्तिता. हे आवण मेरिकुट्टी अध्यापिकायाः गृहपुत्र. स कस्य विद्यालयस्य अध्यापिका भवति? वर्षात् पूर्वम् इळङ्गवं LP विद्यालये पाठिता अध्यापिका भवति. ओ सा अध्यापिका विद्यार्थिं श्वानगृहे सम्प्रवेशकारणेन विद्यालयात् निष्कासिता अध्यापिका. आं तस्याः गृहं मया गन्तव्यं तं दृष्टव्यं. गृहं समीपे एव, किन्तु विद्यालयात् निष्कासिता अध्यापिका मनोदुःखं साമ്പത്തികप्रश्नाः इत्यनेन कारणेन आत्महत्या कृतवती. दर्शनम् इच्छति चेत्
अस्य क्రైస్తवदेवालयस्य श्मशानं गच्छति। अध्यापिके क्षम्यतां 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 मम एकेन असत्यकथनेन भवत्याः जीवितं दायित्वं च नष्टं भवति। अहं क्षमां न अर्हामि। एतेन कारणेन मम अवस्था बहु कष्टमासीत्। उद्योगार्थं विदेशगमनसमये दोषदृक्कैः दत्तलहरिवस्तु व्यामयान निस्तानहे आरक्षकेन गृहीत अहं 12 वर्षाः विदेशकारागृहे शिक्षाम् अनुभवति। इयं शिक्षा भवति कृता प्रवृत्त्याः तुल्यं न भवति इत्यहम् अवगच्छामि। क्षम्यतां क्षम्यतां कृपया क्षम्यताम्।